वेलकम टू ईपीजी पाठशाला। ईपीजी पाठशालायाः कृते स्वागतं व्याहरामः। मम नाम जय रामकृष्णः इति तिरुपतिस्थ राष्ट्रीय संस्कृत विद्यापीठस्य व्याकरण विभागे आचार्योऽस्मि। सम्प्रति महाभाष्यस्य प्रथमाह्निके शब्दस्य ज्ञाने धर्मः उत प्रयोगः इति पाठः प्रचलति। आदौ पाठस्य मुख्यांशाः एवं भवन्ति। शब्दस्य ज्ञानं धर्मं जनयति वा उत शब्दस्य प्रयोगः इति शंका भाष्ये कृता। शब्दस्य ज्ञाने धर्मः इत्युक्ते केचन दोषाः तत्र प्रोक्ताः। यथा ज्ञाने धर्मः इत्यङ्गीकारे अधर्माधिक्यापत्तिः, एवमेव ज्ञाने धर्मः इति पक्षः न युज्यते इत्यत्र अन्यदपि प्रमाणं प्रदर्शितं। प्रयोगे धर्मः इति पक्षः अत्र प्रतिपादितः। तदनन्तरं सिद्धान्तितः पक्षः कः इत्येवमाद्याः अंशाः अद्यतने पाठे विचारताम् अर्हन्ति। अतीते पाठे ऊष तेर चक्र पेच इत्यादीनां शब्दानां लोके अप्रयुक्तानां प्रयोगः दृश्यते, कथमिदं युज्यते इति शंका, तन्निराकरणप्रकारश्च विचारितः अतीते पाठे। सम्प्रति अस्मिन् पाठे शब्दस्य ज्ञाने धर्मः उत प्रयोगे इत्यंशः प्रस्तूयते। अत्र पक्षद्वयमपि विस्तरेण विचार्यते। अस्मिन् प्रसंगे कश्चन लौकिकन्यायः प्रस्तुतः भगवता भाष्यकृता पतञ्जलिना। यथा कृतप्रयत्नाश्च अप्रवीणाः भवन्ति इति अकृतप्रयत्नाश्च प्रवीणाः भवन्ति इत्येवं दृष्टान्तः तत्र प्रसंगात् भगवता भाष्यकृता प्रोक्तः। सः प्रसंगः कः इति निरूप्यते। एवमेव सुप्रसिद्धोऽयं न्यायः कूपखानकन्यायः इति। सोऽपि अस्मिन् पाठे शब्दस्य ज्ञाने धर्मः उत प्रयोगे इति पाठे कूपखानकदृष्टान्तोऽपि प्रतिपाद्यते। एकः पूर्वपरयोः इति सूत्रे भाष्ये भगवता पतञ्जलिना प्रोक्तं यथा एकः शब्दः सम्यक् ज्ञातः शास्त्रान्वितः सुप्रयुक्तः स्वर्गे लोके कामधुग् भवति इति। अत्र प्रश्नः, किं सम्यक् ज्ञातः शब्दः कामधुग् भवति, सुप्रयोगाद् सम्यक् ज्ञातत्वम् अनुमीयते इति। नाम एकः शब्दः सम्यक् ज्ञातः सुप्रयुक्तः इत्युक्ते सम्यक् ज्ञातः यः शब्दः सः शब्दः अस्माकं कामान्दोग्धि वा, तेन किं सुप्रयोगेण सम्यक् ज्ञातत्वम् अनुमीयते वा, उत सुप्रयुक्तः कामधुग् भवति सुप्रयुक्तत्वं सम्यक् ज्ञानाद् अनुमीयते वा इति। एतावता किं जातं, सम्यक् ज्ञातः कामधुग् भवति इत्युक्ते इदं कथं ज्ञायते इत्युक्ते सुप्रयोगाद् सम्यक् ज्ञातत्वम् अनुमीयते।
केनचित् पुरुषेण यथा यथा साधुशब्दाः प्रयुक्ताः सुशब्दाः प्रयुक्ताः तेषां सुशब्दानां प्रयोगेण ओ अयं सम्यक् शब्दान् जानाति इति सुप्रयोगेण हेतुना सम्यक् ज्ञातत्वम् अनुमीयते इत्येकः अंशः। अथवा सुप्रयुक्तः कामधुग् भवति सुप्रयुक्तत्वं सम्यक् ज्ञानात् अनुमीयते एव इति। एतावता उभयमपि अत्र सम्भवति। सुप्रयोगात् धर्मः इति सुज्ञानात् धर्मः इति उभयमपि अत्र प्रतीयते। कुतः इत्युक्ते अस्यां श्रुतौ उभयं श्रूयते। एकः शब्दः सम्यक् ज्ञातः तदनन्तरं सुप्रयुक्तः इति। अतः इयं शङ्का याति सम्यक् ज्ञातः शब्दः कामधुग् भवति वा उत सुप्रयुक्तः शब्दः कामधुग् भवति वा इति संशयस्य बीजम् इदमेव। तत्र कश्चन न्यायः अस्ति यथा यदेकस्मात् अपूर्वं तदितरत् तदर्थम् इति। द्वयोः समानतया फलसम्बन्धः न भवति विकल्पस्तु न। अतः एकस्य प्राधान्यम् अपरस्य अप्राधान्यम् इति वक्तव्यम्। पुनः अत्र एकस्य प्राधान्यम् इत्युक्ते ज्ञानस्य वा नो चेत् प्रयोगस्य वा। एवम् अपरस्य अप्राधान्यम् इत्युक्ते पुनः इयमेव शङ्का। ज्ञानस्य अप्राधान्यं वा प्रयोगस्य वा इति। तत्र अन्यः कश्चन न्यायः अस्ति प्रथमं वा नियम्येत इति। अनेन न्यायेन प्रयोगस्यैव प्राधान्यं प्राप्नोति। अतः उक्तं सर्वत्रैव हि विज्ञानं संस्कारत्वेन गम्यते पराङ्गञ्चात्मविज्ञानात् अन्यत्रेत्यवधार्यताम् इति। ज्ञानस्य ज्ञेयशेषतया न धर्मजनकत्वं। नाम ज्ञेयः इत्युक्ते प्रयोगः। ज्ञेयस्य शेषतया ज्ञानं भवति इति हेतोः शेषस्य ज्ञानस्य धर्मजनकत्वं नास्ति। प्रयोगाङ्गतया दृष्टार्थत्वाच्च प्रयोगस्यैव प्राधान्यम् इत्येवम् आक्षेपः अत्र पृतः। तत्र उक्तं नाम शब्दस्य ज्ञाने धर्मः इत्युक्ते दोषः प्रोक्तः यथा ज्ञाने धर्म इति चेत् तथा अधर्मः इति। भाष्यकाराणाम् अत्र आशयः भवति यः साधून् शब्दान् जानाति अपशब्दानपि सः जानात्येव। यथा साधुशब्दज्ञाने धर्मः एवम् अपशब्दज्ञाने अधर्मः प्राप्नोति। एवञ्च धर्मजनकज्ञानविपरीतत्वात् अपशब्दज्ञानात् अधर्मस्य प्राप्तिः। अत्र कः आशयः इत्युक्ते यः कोऽपि जनः लोके साधून् शब्दान् जानाति इत्युक्ते अपशब्दानपि सः जानात्येव। तथा च किं जातम् एकः शब्दः सम्यक् ज्ञातः कामधुग् भवति इत्युक्ते साधुशब्दज्ञानेन यथा धर्मः प्राप्यते अपशब्दानपि असौ जानाति इति हेतोः अधर्मोऽपि प्राप्नोति। अतः धर्मजनकज्ञानविपरीतत्वात् अपशब्दज्ञानात् अधर्मस्य प्राप्तिः। यथा लोके विषमिश्रितं मध्वन्नमपि वर्जनीयमेव भवति। नाम यद्यपि मधुना सिक्तम् अन्नं मध्वन्नं
नाम अवश्यं तत्र चिन्त्यते अत्यन्तं मधुरं भवति कुतः इत्युक्ते मधुयुक्तत्वात् इति भक्षणाय यः तत्र प्रयुङ्क्ते क्रमेण सः जानाति भोः इदमन्नं यद्यपि मधुयुक्तं किन्तु विषमिश्रितं भवति इत्युक्ते स पुरुषः न कदापि विषमिश्रितं मध्वन्नमपि भुङ्क्ते न हि भुङ्क्ते। तद्वत् व्याकरणशास्त्रस्यापि स्थितिः कथम् आगता इत्युक्ते सम्यक् ज्ञातश्चेत् एकैकोऽपि शब्दः सम्यक् ज्ञातश्चेत् सः अर्थात् सम्यक् ज्ञातः शब्दः धर्मं जनयति इत्युक्ते अङ्गीकुर्मः। किन्तु झटिति यः शब्दान् जानाति अपशब्दानप्यसौ जानाति इत्युक्ते तर्हि व्याकरणशास्त्रस्य अध्ययनं साधुशब्दज्ञानार्थमेव इति एतावत्पर्यन्तं केनचित् पुरुषेण चिन्तितं। किन्तु अपशब्दानां ज्ञानमपि भवति यदा बुद्धिरागता तर्हि इदं व्याकरणं सर्वात्मना वर्जनीयमेव। अतः व्याकरणशास्त्रं शब्दज्ञाने अनुपादेयमेव। कथञ्चिदपि शब्दज्ञानार्थं व्याकरणशास्त्रं नाध्येतव्यमेव इति बुद्धिरायाति कस्यचन मनुष्यस्य। अथवा भूयान् अधर्मः प्राप्नोति भूयांसः अपशब्दाः अल्पीयांसः शब्दाः एकैकस्य शब्दस्य बहवः अपभ्रंशाः। अयं वदति नाम शब्दस्य ज्ञाने धर्मः इति पक्षे पूर्वं किमुक्तं यः शब्दान् जानाति अपशब्दानप्यसौ जानाति इति हेतोः शब्दस्य ज्ञाने यथा धर्मः एवम् अपशब्दज्ञानात् अधर्मः प्राप्नोति इति पूर्वमुक्तं। स एव इदानीं वक्ति भोः तदपि न तदपेक्षयापि अत्यन्तं तत्र भयानकस्थितिः। का सा स्थितिः? भूयान् अधर्मः प्राप्नोति। धर्मस्तु स्वल्प एव, अधर्मस्तु भूयान् अतिशयितः अधर्मः प्राप्नोति। कुतः इत्युक्ते भूयांसः अपशब्दाः। एकः साधुशब्दः अस्ति चेत् लोके तस्य साधुशब्दस्य अपशब्दाः अपभ्रंशाः बहवो भवन्ति। अल्पीयांसः शब्दाः एकैकस्य शब्दस्य बहवो उपभ्रंशाः। अत्र दृष्टान्तः दीयते। यथा गौः इति शब्दः अस्ति। अयं शब्दः व्याकरणशास्त्ररीत्या निष्पन्नः साधुरयं शब्दः। किन्तु गावी गोणी गोता गोपोतलिका इत्येवमादयः शब्दाः अपि सन्ति। एतेषामपि शब्दानाम् अर्थः अस्ति गौः इत्येव। साधुशब्दः एक एव। असाधवस्तु गावी गोणी गोता गोपोतलिका एतावता भाष्यकारः न तूष्णीं बभूव इत्येवमादयः इत्यपि सः उवाच। केवलम् एते चत्वारः एव इति नास्ति, इतोपि अन्ये अपशब्दाः भवन्ति। अतः भूयांसः अपशब्दाः अल्पीयांसः साधुशब्दा इति हेतोः भूयान् अधर्मः प्राप्नोति। अत्र भाष्ये भूयांसः अल्पीयांसः इत्युभयत्रापि ईयसुन् प्रत्ययः। यथा अतिशयेन बहुः इत्यस्मिन्नर्थे बहवः इत्यस्मिन्नर्थे बहुशब्दात् ईयसुन् प्रत्ययः। एवं अल्पशब्दात् ईयसुन् प्रत्ययः। तत्र बहुशब्दे बहोर्लोपो भूच बहोः इति सूत्रेण बहुशब्दस्य स्थाने भू इत्यादेशः भवति। तथा च बहु ईयस् इति स्थिते बहुशब्दस्य स्थाने भू आदेशे
अनेनैव सूत्रेण ईयसुन् इत्यत्र ईकारस्य लोपे भूयस् सकारान्तः पुंलिङ्गः भूयस् शब्दः भूयान् भूयांसो भूयांसः एवम् अतिशयेन अल्पाः अल्पीयान् अल्पीयांसो अल्पीयांसः इत्येवं भूयान् अधर्मः प्राप्नोति एवं अल्पीयान् धर्मः प्राप्नोति इति अपभ्रंशोपशब्दः स्यात् इत्यमरकोशवचनानुसारम् अपशब्दः इत्युक्ते अपभ्रंशः इति पर्यायः भवति। तत्र अपशब्दस्य लक्षणमुक्तं क्वचित् यथा त एव शक्तिवैकल्यात् प्रमादालसतादिभिः अन्यथोच्चारिताः शब्दाः अपशब्दा इति रीताः। ये साधुशब्दाः शक्तिवैकल्यात् प्रमादात् अलसता कारणाद्वा यदि अन्यथा उच्चारिताश्चेत् अपशब्दाः भवन्ति। गौः इति शब्दः साधुः, किन्तु शक्तिवैकल्यात् इत्युक्ते व्याकरणशास्त्रज्ञानाभावादित्येव अर्थः। सः गौः इति न प्रयुङ्क्ते, पूर्वमुक्तं किल गावी गोणी इत्यादिकं सः प्रयुङ्क्ते, अपशब्दः सः भवति। कदाचित् किं भवति, व्याकरणमधीतवान् स्यादेव प्रमादवशात् अपशब्दप्रयोगः, प्रमादात् अलसत आलस्यादिनापि हेतुना अन्यथा उच्चारिताः शब्दाः, नाम शास्त्रे यथा सः शब्दः प्रक्रियावशात् निष्पन्नः तद्विरुद्धतया उच्चारितश्चेत् सः शब्दः अपशब्दः इति कथ्यते। आभीरादिगिरः काव्येष्वपभ्रंश इति स्मृतः। आभीरादिगिरः नाम ग्रामीणानां याः गिरः भवन्ति, ये शब्दाः भवन्ति, ते एव काव्येषु अपभ्रंशः इति व्यवह्रियन्ते। शास्त्रेषु संस्कृतादन्यत् अपभ्रंशतयोदितः। संस्कृतादन्यत् इत्युक्ते व्याकरणशास्त्रप्रक्रियापेक्षया तद्विरुद्धतया ये शब्दाः उच्चारिताः ते अपभ्रंशाः इत्युच्यन्ते। एतावता अपशब्दाः इत्युक्ते वा अपभ्रंशाः इत्युक्ते वा पर्यायत्वम् एतेषाम् अस्ति इति सूचितम्। एवञ्च गौः इति एकस्य साधुशब्दस्य गावी इत्यादयः नैके अपभ्रंशाः, अपभ्रंशानां बहुत्वात् तेषामपि ज्ञानात् ज्ञाने धर्मः इति पक्षः न युज्यते एव इति पूर्वपक्षिणः शङ्का। तदानीम् उक्तम् आचारे नियमः, आचारे पुनः ऋषिः नियमं वेदयते, ते सुरा हेलयो हेलयितु कुर्वन्तः परा बभूवुः। किञ्च शब्दस्य ज्ञाने धर्मः इति वक्तुं न शक्यते। कुतः इत्युक्ते ते सुरा हेलयो हेलयितु कुर्वन्तः परा बभूवुः इति। नाम कुर्वन्तः इत्युक्ते प्रयोगं कुर्वन्तः परा बभूवुः इति। अनेन किं ज्ञायते, शब्दस्य अज्ञानवशात् तेषां पराभवः न जातः, किन्तु साधुशब्दप्रयोगाभावादेव। अत्र पूर्वमिदमुक्तं तत् स्मर्तव्यं। शब्दानुशासनस्य आनुषङ्गिकप्रयोजनेषु आद्यं प्रयोजनमुक्तं ते सुराः इति। तत्र उक्तम् असुराः परा बभूवुः इति। कुतः ते परा बभूवुः इत्युक्ते हे अलयः इति अपशब्दप्रयोगेण कारणेन ते परा बभूवुः, न तु ज्ञानेन।
अत्र स्पष्टम् इतः पूर्वमुक्तं पुनरप्युच्यते तेसुरा हेलयो हेलयितु कुर्वन्तः परा बभूवुः इति। अत्र भाष्ये आचारे नियमः इति वर्तते। आचारः नाम प्रयोगः इत्यर्थः। आचारे पुनः ऋषिः नियमं वेदयते इत्युक्तम्। अत्र भाष्ये ऋषिः नाम वेदः इत्यर्थः। एवञ्च अपशब्दप्रयोगादेव अधर्मः न तु ज्ञानात्। अतः ज्ञानात् धर्मः इति प्रतिपादनं वेदवचनविरुद्धमेव इति आक्षेप्तुः आशयः। तदानीं भाष्ये प्रोक्तं ओ शब्दस्य ज्ञाने धर्मः इति पक्षः न युज्यते वा? भवतु अस्तु तर्हि प्रयोगे नाम प्रयोगे धर्मः नाम साधुशब्दज्ञानेन धर्मः किन्तु साधुशब्दप्रयोगे धर्मः इत्येव अङ्गीकुर्मः, कापि क्षतिः नास्ति इत्युक्तम्। अस्तु तर्हि प्रयोगे इति। तदुपरि कश्चन आक्षिपति यदि प्रयोगे धर्मः सर्वो लोको अभ्युदयेन युज्येत इति। एतावत्पर्यन्तं शब्दस्य ज्ञाने धर्मः इत्यत्र आक्षेपः प्रदर्शितः, तदर्थं सः पक्षः परित्यक्तः। भवतु प्रयोगे धर्मः इति वदामः इत्युक्ते तत्रापि पुनः आक्षेपः अस्ति यदि प्रयोगे धर्मः सर्वो लोको अभ्युदयेन युज्येत इति। तथा च शास्त्रे अकृतश्रमः इत्युक्ते अनधीतव्याकरणः अपि धर्मं प्राप्नुयात् इति। अत्र सर्वो लोकः अभ्युदयेन युज्येत इति भाष्ये लोकः इति शब्दः अस्ति। लोकस्तु भुवने जने इति अमरकोशवचनानुसारम् अत्र लोकः नाम जनः इत्यर्थः। अभ्युदयः इत्युक्ते इष्टलाभः अथवा उन्नतिः स्यात् इत्युक्ते यः व्याकरणं नाधीते सोऽपि औन्नत्यं प्राप्नुयात् इति अर्थः। तदुपरि भगवान् भाष्यकारः पृच्छति, अरे कश्च इदानीं भवतो मत्सरः यदि सर्वो लोको अभ्युदयेन युज्येत कः तव मत्सरः? अत्र मदीहर्षे इति दिवादिगणपठितात् धातोः कुरु भूमदिभ्यः कित् इति औणादिकेन सूत्रेण सरप्रत्यये कृते मत्सरः इति शब्दः सिद्ध्यति। करिचे इति चर्तं दकारस्य। मत्सरः नाम अन्यशुभद्वेषः। अन्येषां शुभं प्राप्यते इत्युक्ते तत्र कश्चन द्वेष्टि तेषां न कदापि शुभं भवतु अशुभमेव भवतु तदेव मत्सरः इत्युच्यते। यथा कथासरित्सागरे निसर्गसिद्धो नारीणां सपत्नीषु हि मत्सरः। सपत्न्यः नाम समानः पतिः यासां ताः सपत्न्यः नाम एकस्य पुरुषस्य बह्व्यः पत्न्यः यदा भवन्ति तासां पत्नीनां परस्परं सपत्नी इति व्यवहारः। सपत्नीषु नारीणाम् अवश्यं यः मत्सरः इति वर्तते सः निसर्गसिद्धः इत्युक्ते स्वभावसिद्धः इति। इत्युक्ते या कापि सपत्नी स्वस्याः सपत्न्याः शुभं भवतु इति न कदापि कामयते तदेव मात्सर्यम् इत्युक्ते भवतु। एवञ्च अनधीतव्याकरणेनापि यदि धर्मः प्राप्येत तव कुतः द्वेषः इति भाष्यकाराणाम् आक्षेपः। तदा पूर्वपक्षी वदति भोः मम मत्सरः कोऽपि नास्ति, न खलु कश्चिन् मत्सरः,
प्रयत्नानर्थक्यन्तु भवति। किमिदं प्रयत्नानर्थक्यं नाम इत्युक्ते स एव वदति फलवता च नाम यत्नेन भवितव्यं न च प्रयत्नः फलाद् व्यतिरेच्यः। न च इत्युक्ते न हि इत्यर्थः। नाम यः कोऽपि प्रयत्नः अथवा प्रयासः अस्माभिः क्रियते चेत् तस्य प्रयत्नस्य अथवा तस्य प्रयासस्य केनचित् फलेन भाव्यम्। अतः न हि प्रयत्नः फलाद् व्यतिरेच्यः। नाम प्रयत्नं विनापि फलं सिद्ध्यति इत्युक्ते तर्हि अन्येन पुरुषेण प्रयत्नेन फलं साध्यते, इतरेण तु पुरुषेण प्रयत्नं विनापि तत् फलं साध्यते चेत् पूर्वेण पुरुषेण यः प्रयत्नः कृतः तस्य प्रयत्नस्य नैष्फल्यं स्यात्। वैयाकरण अवैयाकरणकृतप्रयोगयोः समानफलकत्वे प्रयत्नः निष्फलः। एकः देवदत्तः इत्याख्यः वैयाकरणः, अपरः यज्ञदत्तः इत्याख्यः अवैयाकरणः। देवदत्तः व्याकरणम् अधीत्य साधून् शब्दान् प्रयुङ्क्ते, अयं यज्ञदत्तस्तु अवैयाकरण इति पूर्वमुक्तं, व्याकरणमनधीत्यापि साधून् शब्दान् प्रयुङ्क्ते। तर्हि देवदत्तेन महता श्रमेण यद्व्याकरणाध्ययनज्ञानं प्राप्तं तत् निष्फलमेव स्यात्। अतः व्याकरणाध्ययनरूपप्रयत्नस्य किञ्चित् फलमेषितव्यम्। केवलं प्रयोजनं विनापि अध्ययनं न कोऽपि करोति इति हेतोः फलं किमपि एषितव्यमेव यत्र कुत्रापि लोके। यत्नः क्रियते इत्युक्ते फलं यदि स्यात् तदेव यत्नः क्रियते। अन्यस्तु यत्नं विनापि फलं लभते इत्युक्ते अन्येन यः यत्नः कृतः तस्य नैष्फल्यापत्तिः इत्याशयः। ननु च तदानीं भाष्यकाराः वदन्ति ननु च ये कृतप्रयत्नास्ते साधीयः शब्दान् प्रयोक्ष्यन्ते अतएव साधीयोऽभ्युदयेन योक्ष्यन्ते। तथा च व्याकरणसंस्कारवतां बह्वपूर्वद्वारा बहुतरः अभ्युदयः इत्यर्थः। नाम सत्यं भवदुक्तं सत्यम्, एकस्तु व्याकरणमनधीत्यापि साधून् शब्दान् प्रयुङ्क्ते, अन्यस्तु व्याकरणमधीत्य साधून् शब्दान् प्रयुङ्क्ते। किन्तु व्याकरणमधीत्य यः साधून् शब्दान् प्रयुङ्क्ते तस्य अधिकं फलं भवति। अतः कुतः द्वेषः इति। तदानीं नैव भोः, लोके व्यतिरेकोऽपि वै लक्ष्यते, दृश्यन्ते हि कृतप्रयत्नाश्च अप्रवीणाः अकृतप्रयत्नाश्च प्रवीणाः, तत्र फलव्यतिरेकोऽपि स्यात्। स्पष्टमुक्तं, कृतप्रयत्नाश्च अप्रवीणाः महता प्रयासेन गुरुकुले गत्वा तत्र अध्ययनं कृत्वा शास्त्राध्ययनं कुर्वन्ति, किन्तु समर्थाः न भवन्ति। केचित्तु अन्यत्र क्वापि गच्छन्ति, केवलम् इतरत्र दृष्ट्वा वा श्रुत्वा वा साधून् शब्दान् प्रयुञ्जते, अकृतप्रयत्नाश्च ते प्रवीणाः भवन्ति। अतः फलव्यतिरेकोऽपि स्यात्। अनधीतव्याकरणाः अपि प्रयोगकुशलाः भवन्ति केचन, मुग्धवैयाकरणापेक्षया प्रौढः अवैयाकरणः सुशब्दान् प्रयुङ्क्ते, तथा च व्याकरणाध्ययनं व्यर्थमेव स्यात् इति आक्षेपः। अनया रीत्या शब्दस्य ज्ञाने धर्मः प्रयोगे वा इति पक्षद्वयमपि दुष्टमेव इति। अतएव आदौ शङ्कितम्, एतत्सर्वं मनसि निधाय आदौ शङ्का कृता, किं शब्दस्य ज्ञाने धर्मः उत प्रयोगे इति। पक्षद्वयस्य दुष्टत्वे सिद्धान्तितम्। एवं तर्हि नापि ज्ञाने एव धर्मः नापि प्रयोगे एव, किं तर्हि शास्त्रपूरके प्रयोगे अभ्युदयस्तत्तुल्यं वेदशब्देन। वेदशब्दाः अपि एवं वदन्ति, योग्निष्ठोमेन यजते यवचैरमेवं वेद, योग्निन्नाचिकेतं चनुते यवचैरं वेद इति। भवदुक्तरीत्या शब्दस्य ज्ञाने धर्मः इति न,
शब्दस्य प्रयोगे धर्मः इत्यपि न, शास्त्रज्ञानपूर्वके प्रयोगे सति न उभयं यत्र भवति तदेव वेदशब्देन तुल्यं भवति। यथा य उचैनं वेद इति नाम वेदशब्दानां ज्ञात्वा अनुष्ठानं, तथा लौकिकशब्दानामपि प्रकृतिप्रत्ययादिज्ञानपूर्वकं प्रयोगे अभ्युदयः। अतः केवलं ज्ञानेन न धर्मः, केवलं साधुशब्दप्रयोगेणापि न धर्मः, किन्तु पूर्वमुक्तया रीत्या शास्त्रप्रक्रियाज्ञानपूर्वके साधुशब्दप्रयोगे अभ्युदयः नाम धर्मः भवति इति। अथ एतावता किं जातं, ज्ञाने धर्मः इति पक्षः त्यक्तः, प्रयोगे धर्मः इति पक्षोऽपि त्यक्तः। तर्हि कः पक्षः आश्रितः एतावत्पर्यन्तम् इत्युक्ते साधुशब्दज्ञानपूर्वके प्रयोगे धर्मः भवति इति सिद्धान्तितम्। अनन्तरं भाष्यकाराः वदन्ति अथवा पुनरस्तु ज्ञाने एव धर्मः इति। किं भोः पूर्वम् आक्षेपः कृतः ज्ञानाय धर्म इति चेत् तथा धर्मः इत्याक्षेपः कृतः इति चेत् अयम् आक्षेपः परिहर्तुं शक्यः। कुतः कथम् इत्युक्ते शब्दप्रमाणकाः वयं, यत् शब्दाः तदस्माकं प्रमाणं, शब्दस्य शब्दज्ञाने धर्ममाह न अपशब्दज्ञाने अधर्मं। कोऽर्थः इत्युक्ते एकशब्दः सम्यक् ज्ञातः धर्मजनकः भवति इत्युक्तं, न तु एकशब्दः सम्यक् यः न ज्ञातः तदानीम् अधर्मः इति तत्र नोक्तम्। अत्र यश्च पुनः अशिष्टाप्रतिषिद्धं नैव तद्दोषाय भवति न अभ्युदयाय। यश्च पुनः अशिष्टाप्रतिषिद्धं नैव तद्दोषाय भवति नाभ्युदयाय इति। तत्र दृष्टान्तः दत्तः तद्यथा हिक्कित हसित कण्डूयितानि नैव दोषाय भवन्ति नाभ्युदयाय इति। केषाञ्चित् अयम् अभ्यासः भवति, हिक्कितं हसितं कण्डूयितम् इति। नाम इतरेषां सकाशे भाषणवेलायां हिक्कितं नाम किम् इत्युक्ते किञ्चित् नाम शब्दप्रयोगवेलायां क्लेशः अनुभूयते। यथा इत्येवं रीत्या तत् हिक्कितम् इति भवति। हसितं नाम केचन हसन्त एव भाषमाणाः भवन्ति। केषाञ्चित् अभ्यासः भवति सर्वदा कण्डूतिः भवति, कण्डूयनं कुर्वन्तः भाषन्ते। एतेन वा हिक्कितेन वा हसितेन वा कण्डूयितेन वा यद्भाषणं तद् हिक्कितं तद्धसितं तत् कण्डूयितं वा दोषायापि न भवति अभ्युदयायापि न भवति इति। तद्वद् अत्रापि भवति। अथवा अभ्युपाय एव अपशब्दज्ञानं शब्दज्ञाने, यो हि अपशब्दान् जानाति शब्दानप्यसौ जानाति तदेवं ज्ञाने धर्मः इति ब्रुवतः अर्थादापन्नं भवति अपशब्दज्ञानपूर्वके शब्दज्ञाने धर्मः इति। नाम भवतु अपशब्दज्ञानं भवतु, नाम तावतापि यः अपशब्दान् जानाति सः साधुशब्दानपि जानात्येव। अतः ज्ञाने धर्मः इत्युक्ते असाधुशब्दज्ञानेपि अधर्मः भवति। कुतः इत्युक्ते असाधुशब्दज्ञानं साधुशब्दस्य द्वारं भवति। कथम् इत्युक्ते वह्यानयन नान्तरीयकं पात्रमिव साधुशब्दज्ञानाय अपशब्दज्ञानं नान्तरीयकम् इति। नाम कुत्रचित् यागशालायां वह्निः आनेयः भवति। कथं वह्निरानीयते इत्युक्ते हस्ते धृत्वा नानीयते। किं तर्हि तदर्थमेकं पात्रं भवति वह्न्यानयनार्थं, तत्तु नान्तरीयकं भवति, नाम अविनाभावे।
పాత్రం వినా కేవలం హస్తేన కోపి వహ్నిమానయితుం న ప్రభవతి. అతః యథా తత్ర వహ్న్యానయన పాత్రం నాంతరీయకం తేనైవ వహ్నిః తత్ర ఆనేతుం శక్యతే తద్వత్ అపశబ్దజ్ఞానం కదాచిత్ నాంతరీయకమేవ భవతి తేన కిం సాధ్యతే సాధుశబ్దజ్ఞానం సాధ్యతే. అతః అపశబ్దజ్ఞానం సాధుశబ్దజ్ఞానే నాంతరీయకం తథా చ అపశబ్దజ్ఞానం సాధుశబ్దజ్ఞానే సాధనమేవ భవతి న కోపి దోషః. అథవా కూపఖానకవదేతద్ భవిష్యతి తద్యథా కూపఖానకః కూపం ఖనన్ యద్యపి మృదా పాంసుభిశ్చ అవకీర్ణో భవతి సహ అప్సు సంజాతాసు తత ఏవ తం గుణం ఆసాదయతి ఏన స దోషః నిర్హణ్యతే భూయసా చ అభ్యుదయేన యోగో భవతి ఇది. కోర్థః అత్యంతం రమణీయః దృష్టాంతః భాష్యే ప్రదర్శితః. కూపఖానక దృష్టాంతః ఇది అస్య దృష్టాంతస్య వ్యవహారः. లౌకికోయం దృష్టాంతః ప్రసిద్ధశ్చ. యథా కూపఖనన వేళాయాం కూపఖానకः యः భవతి కూపం ఖనన్ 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 అత్యంతం గర్తే అధస్తాత్ అగాధే ప్రవిశతి. తత్ర కిం భవతి స్వేదः యాతి వాయుః తత్ర న లభ్యతే దాహः భవతి నామ పిపాసా భవతి అథాపి తం క్లేశం సోఢ్వా ఏవ సహ కూపం ఖననం భవతి. యదా నామ మృత్తు ఉపరి భవతి పాంసవः భవంతి కింటు ఏవం అధః గతే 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 సతి జలం యదా లబ్ధం తదానీం తేన జలేన సహ తస్య ఉపరి యా మృత్తికా పతిత తత్ర ఆత్మానం శుద్ధం కరోతి. ఏవం తత్ర జలం పిబతి స్వేదః గచ్చతి శుద్ధः భవిష్యతి. నామ పూర్వం యః మృదాపాంసుభిశ్చ అవకీర్ణः ఆసీత్ స ఏవ పురుషः ఇదానీం జలే నిష్పన్నే సతి తత్ర పూర్వం యః దోషः స్వేదాదిః దోషः సర్వోపి దోషः నివర్తతే భూయసా చ అభ్యుదయేన యోగో. ఏవం ఇహ అపి యద్యపి అపశబ్దజ్ఞానే అధర్మః తథాపి యస్తు అసౌ శబ్దజ్ఞానే ధర్మః తేన సహ దోషः నిర్ఘానిష్యతే భూయసా చ అభ్యుదయేన యోగో భవతి. అతః శబ్దస్య జ్ఞానే ధర్మః ఇతి పక్షः అపి సుతరాం స్వీకర్తుం శక్యతే ఏవ. అనంతరం పూర్వముక్తం పూర్వపక్షిణ ఆచారే నియమః ఇతి. నామ హేలయో హేలేతు కుర్వంతః పరాభవో ఇతి మంత్రం స్వీకృత్య ఆచారే నియమః ఆచారే పునః ఋషిః నియమం వేదయతే ఇత్యేవం ప్రయోగస్యైవ ప్రాధాన్యం తత్ర నామ శబ్దస్య ప్రయోగే ఏవ ధర్మః ఇతి. సత్యం యాజ్ఞే కర్మణి సహ నియమః. నామ సాధుశబ్ద ప్రయోగేణ ధర్మః ఇతి యాజ్ఞే కర్మణి. ఏవం హి శ్రూయతే యర్వాణస్తర్వాణో నామ ఋషయో బభూవుః ప్రత్యక్ష ధర్మాణః పరాపరజ్ఞాః విదిత వేదితవ్యాః అధిగత యాథాదథ్యాస్తే తే తత్ర భవంతః పూజ్యాః యద్వానః తద్వానః ఇతి ప్రయోక్తవ్యే. యద్వానః ఇత్యస్య స్థానే యర్వాణః ఇతి తద్వానస్థః ఇత్యస్య స్థానే తర్వాణః ఇది ప్రయుంజతే. లౌకిక వ్యవహారే తత్రాపి కుత్ర కేవలం యద్వానః తద్వానః ఇది ప్రయోగే ఏవ యర్వాణః తర్వాణః ఇది ప్రయుంజతే. యాజ్ఞే కర్మణి పునః తే న అపభాషంతే. అసురాణాం విషये తథా నాస్తి. తైః పునః అసురైః యాజ్ఞే కర్మణి అపభాషితం అత ఏవ తే పరాభూతాః. ఏవంచ సుశబ్ద ప్రయోగాద్ ధర్మః అపశబ్ద ప్రయోగాద్ అధర్మః ఇతి నియమః యజ్ఞే ఏవ.
अतः तत्रैव प्रयोगनियमः लोके तु सः नियमः नास्ति अत्र दृष्टान्तः पूर्वमुक्तः तस्मिन् दृष्टान्ते यद्वानस्तद्वान इति प्रयोक्तव्ये प्रत्यक्षधर्माणः इत्युक्ते योगज प्रत्यक्षेण सर्वं विदितवन्तः इत्यर्थः परापरज्ञाः इत्युक्ते परां विद्याम् अपरां विद्यां च ये जानन्ति ते इत्यर्थः विदितवेदितव्याः श्रवण मनन निदिध्यासन संपन्नाः अधिगत याथातथ्याः इत्युक्ते वेदितव्यस्य यत् यथा तथा स्वरूपं शुद्धचिदानन्द रूपं तत् अधिगतं प्रत्यक्षेण तैः प्राप्तम् एतादृशाः महानुभावास्ते अत्र यथा तथमेव इत्यर्थे चतुर्वर्णादीनां स्वार्थे उपसंख्यानम् इति वार्तिकेन यथा तथा शब्दात् शै प्रत्यये आदिवृद्धौ च याथातथ्यम् इति भवति ते महानुभावाः यद्वा इत्युक्ते यद्वस्तु तद्वा तद्वस्तु वर्ततां नाम यत्किञ्चित् भवतु नः अस्माकं किम् इत्यर्थप्रतिपादनेच्छया यद्वानः तद्वानः इति प्रयोक्तव्ये यर्वाणस्तर्वाणः इति प्रयुक्तवन्तः अतः तन्नामका एव ते सम्पन्नाः अतः तेषां नाम अपि यद्वानः तद्वानः नाम ऋषयः इति वस्तुतः तेषां नाम यद्वानः तद्वानः इत्येवं रीत्या नास्ति स्वीयं नाम तु भवति किन्तु एवं रीत्या तत्र लोके तैः प्रयोगः लौकिके प्रयोगः एवं रीत्या क्रियते इति हेतोः तन्नाम्ना ते ख्याताः तदेव उक्तं ते च न साधारणमानुषाः किन्तु पूर्वमेदुक्तम् अधिकतयाथातथ्याः कृताकृ इत्येवं रीत्या तानि तानि लक्षणानि महालक्षणानि यानि यानि उक्तानि तैः लक्षणैः ते सम्पन्नाः एते महानुभावाः याज्ञे कर्मणि नापभाषन्ते अतः एव तेषां पराभवः न जातः असुरास्तु हेलयो हेलयितु कुर्वन्तः पराबभूयुः इत्युक्ते याज्ञे कर्मणि ते अपभाषितवन्तः इति कारणात् तेषां पराभवः जातः अतः शब्दस्य ज्ञाने धर्मः इति पक्षः युज्यते एव एतावता किं सम्पन्नम् इत्युक्ते सम्प्रति अधीतस्य पाठस्य सारः कः इति चेत् एकः शब्दः सम्यक् ज्ञातः इत्यादिः या श्रुतिः सा श्रुतिः किं शब्दस्य ज्ञाने धर्मं बोधयति उत प्रयोगे इति शङ्का कृता केवलं ज्ञाने वा केवलं प्रयोगे वा न धर्मः कुतः इत्युक्ते शब्दस्य ज्ञाने धर्मः इत्युक्ते केचन आक्षेपाः कृताः एवं प्रयोगे धर्मः इत्युक्तेपि आक्षेपो अस्ति अतः इदं पक्षद्वयं परित्यज्य साधुशब्दज्ञानपूर्वके प्रयोगे धर्मः इति पक्षः व्यवस्थापितः तदनन्तरं तर्हि साधुशब्दज्ञानपूर्वके शब्दप्रयोगे धर्मः इत्युक्ते शास्त्राध्ययनस्य वैयर्थ्यं स्यात् अतः तस्य सार्थक्याय शब्दस्य ज्ञाने धर्मः इत्यपि पक्षः समर्थितः अस्मिन् पक्षे पूर्वं ये दोषाः उक्ताः ते सर्वेपि सदृष्टान्तं निवारिताश्च अस्मिन्नेव पक्षे कूपखानकदृष्टान्तोऽपि प्रदर्शितः तथा च शब्दस्य ज्ञानपूर्वके प्रयोगे धर्मः केवलं साधुशब्दस्य ज्ञानेऽपि धर्मः इति पक्षद्वयमपि भाष्यकाराणां सम्मतमेव इति किं पुनः शब्दस्य ज्ञाने धर्मः उत प्रयोगे इति पाठः एतावता अतीतः इति स्वस्ति।